ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतनां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे आदौ तावत् दुन्योरनुपसर्गे इति धातुः इति सूत्रं पठितं। दु इति धातोः नी इति धातोः च णप्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। दुनोतीति दावः तत्रोक्तं नीसाहचर्यात् सानुबन्धकात् दुनोतेः एव णः दवतेस्तु पचाद्यच् दवः। ततः नयतीति नायः उपसर्गे तु प्रदवः प्रणयः इति भवति इत्युक्तम्। तदनन्तरं विभाषाग्रहः इति सूत्रम् अस्माभिः पठितम्। तत्र ग्रह उपादाने इति धातोः विकल्पेन णप्रत्ययः भवति, पक्षे अच् च भवति इति पठितम्। अच् नाम तदेव पचादि गणे पाठसामर्थ्यात् एषा व्यवस्थितविभाषा भवति। ततः अर्थविशेषे एव णः अर्थविशेषे एव च अच् भवति इत्युक्तम्। तेन जलचरे ग्राहः ज्योतिषी ग्रहः इत्युक्तम्। ततः भवतेश्च इति काशिका इत्युक्तम्। भवो देवः संसारश्च भावाः पदार्थाः। भाष्यमते तु प्राप्त्यर्थात् चुरादिणन्तात् अच् इत्युक्तं। भावः इति च साधितम्। ततः गेहे कः इति सूत्रं पठितं। गेहे कर्तरि ग्रहः कः स्यात् नाम क इति प्रत्ययः भवति इत्युक्तं। गृह्णाति धान्यादिकम् इति गृहम्। ततः तात् स्थात् ग्रहाः दाराः इति च तत्र पठितम्। तदनन्तरं शिल्पिनी ष्वुन् इति सूत्रं पठितं। क्रियाकौशलं शिल्पं तद्वत् कर्तरि ष्वं स्यात् इति सूत्रस्य अर्थः दृष्टः। अत्र वार्तिकं पठितं। नृतिखनिरञ्जिभ्य एव इति। नर्तकः नर्तकी षित्वात् तत्र स्त्रियां ईशः प्रवृत्तिः च दृष्टा अस्माभिः। ततः तत्र खनकः खनकी इत्यविरूपं साधितम्। अत्र वार्तिकं पठितं पुनः। असि अके अने च रञ्जेर्नलोपः वाच्यः इति। रजकः रजकी इति पठितं। तत्रोक्तं भाष्यमते तु नृतिखनिभ्यामेव ष्वं रञ्जेस्तु कुन् शिल्पिसंज्ञयोः इति औणादिकः कुन् प्रत्ययः भवति इत्युक्तम्। टापि रजिका इति सिद्ध्यति। पुंयोगे तु रजकी पुंयोगादाख्यायाम् इत्यनेन ङीष् भवति, अतः रजकी इति सिद्ध्यति इत्युक्तम्। तदनन्तरं गस्थकन् इति सूत्रं पठितं। गायतेः कन् स्यात् शिल्पिनि कर्तरि। गाथकः इति उदाहरणं साधितं। ण्युट् च इति अग्रिमं सूत्रं पठितं। गायतेः ण्युट् इति प्रत्ययोऽपि भवति। गायनः इति साधितं। टिप्वात् गायनी इति भवति इत्युक्तम्। ततः हश्च व्रीहिकालयोः इति सूत्रं पठितं। हाको हाङश्च ण्युट् स्यात् व्रीहौ काले च कर्तरि इति अर्थः दृष्टः।
जहात्युदकमिति हायनो व्रीहिः जहाति भावानिति हायनो वर्षम् इति रूपं तत्र साधितं। जिहीते प्राप्नोति इति अर्थः तत्र ओहाम् ओहाक् इति धातोः अर्थभेदेन कृतः। पश्चात् तदनन्तरं पृसृल्वः समभिहारे वुन् इति पृसृल्वः समभिहारे वुन् इति सूत्रं पठितं। समभिहारग्रहणेन साधुकारित्वं लक्ष्यते। प्रवकः सरकः लवकः इत्यादीनि उदाहरणानि तत्र दृष्टानि। ततः आशिषि च इति सूत्रं पठितम्। आशीर्विषयार्थवृत्तेः वुन् स्यात् कर्तरि इति सूत्रस्य अर्थः दृष्टः। जीवतात् जीवकः इति नाम तत्र वस्तुतः उदाहरणं तु जीवकः इत्येव भवति। तदनन्तरं नन्दकः इति च उदाहरणं पठितं। ततः आशीः प्रयोक्तुर्धर्मः आशासितुः पित्रादेः इयं युक्तिः भवति इति उक्तम्। अत्र च तृतीयाध्यायस्य अष्टाध्याय्याः प्रथमः पादः सम्पन्नः भवति इत्यपि सूचना प्रदत्ता। ततः कर्मण्यण् इति सूत्रारम्भः कृतः। सूत्रस्य अर्थः दृष्टः। कर्मण्युपपदे धातोः अणप्रत्ययः भवति इति सूत्रस्य अस्य अर्थः दृष्टः। ततः कुम्भकारः इति साधयिष्यमाणे उदाहरणे तत्र उपपदसमासः भवति इत्यपि उक्तं। स च समासः समासप्रकरणे अस्माभिः विस्तरेण पठितः उपपदमतिङ् इत्यनेन सूत्रेण इति। ततः कुम्भं करोति इति कुम्भकारः इति अस्माभिः रूपमग्रे साधनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। आशीरिति आशासनम् अयम् इत्थं भूयादिति प्रार्थनं नाम आशासनम् अयम् इत्थं भूयादिति प्रार्थनं शब्दप्रयोक्तृकर्तृकमिति यावत्। ततः आशासितुः पित्रादेः इयम् उक्तिः। इत्थं नन्दकशब्दप्रयोगः। ततः अग्रे उक्तम् इति नैव औचित्यादिति भावः इति तृतीयाध्यायस्य प्रथमः पादः। ततः अथ तृतीयाध्यायस्य द्वितीयः पादः कर्मण्यण् कर्मण्युपपदे इति तत्रोपपदं सप्तमीस्थम् इत्यत्र तत्र इत्यनेन इदं लभ्यते इति तत्रैवोक्तं। प्रत्ययस्तु कर्तर्येव उपपदसमास इति उपपदमतिङ् इत्यनेन इति भावः इति वयम् एतावत् पर्यन्तं व्याख्यागतं भागं पठितवन्तः गते पाठे। अयं पञ्चमः पाठः अस्माकं क्रमे अस्य प्रकरणस्य प्रवृत्तः अभूत्। पूर्वकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे पूर्वकृदन्तप्रकरणस्यास्य षष्ठः पाठः आरब्धः भवति। तत्र उच्यते अग्रे कुम्भं करोतीति कुम्भकारः इति पदं साधनीयं वर्तते। तत्र कर्मभूतम् उपपदं किम् अस्ति? कुम्भम् इति। व्याख्याता कथयति
अस्वपदो लौकिकविग्रहोऽयम् अयम् अलौकिकविग्रहः भवति अस्वपदविग्रहः नित्यसमासः एषः अतः कुम्भकारः कथयति कुम्भ असकार इति अलौकिकविग्रहवाक्ये सुबुत्पत्तेः प्रागेव कारशब्देन कृदन्तेन कुम्भ अस् इति षष्ठ्यन्तस्य समासः इति प्रागेव उक्तं नाम तत्र उपपदसमासप्रपञ्चनवेलायाम् इदम् अस्माभिः विस्तरेण पठितं सम्यक् तर्हि कुम्भः कृ अण् वृद्धिः जायते कुम्भ कृ आर् अ नाम उरणरपरः इति प्रवर्तते इति भावः ततः विभक्तिकार्ये कृते सति कुम्भकार इति प्रयोगः सिद्धः भवति इति भावः एवमेव भाष्यं करोति भाष्यकारः वार्तिकं करोति इति वार्तिककारः इत्यादयः प्रयोगाः अपि सिद्ध्यन्ति अस्य प्रयोगस्य सिद्धिः अस्माकं कृते नूतनः विषयः नास्ति नाम उपपदमतिङ् इत्यादिकं सर्वं पठितं तत्र गतिकारकोपपदानां कृद्भिः सह समासवचनं प्राग् सुबुत्पत्तेः इत्यादिकं पठितं खलु तद् कुम्भः सकार इति अलौकिकविग्रहवाक्ये सुबुत्पत्तेः प्रागेव कारशब्देन कृदन्तेन कुम्भः इति षष्ठ्यन्तस्य समासः इति या पङ्क्तिः अत्र व्याख्यात्र उक्ता वर्तते तस्याः अपि स्पष्टता अस्माकं स्यादेव पूर्वं विस्तरेण एते विषयाः अस्माभिः पठिताः वर्तन्ते गतिकारकोपदानां कृद्भिः सह समासवचनं प्राग् सुबुत्पत्तेः इति व्याघ्री इत्यादीनां रूपसिद्धिः भवतु तदर्थं विस्तरेण अस्माभिः पूर्वं चर्चा कृता वर्तते सम्यक् अग्रे अग्रिमः विचारः अत्र कः क्रियमाणः अस्ति तत् पश्यामः तत्र कथयति व्याख्याता ननु आदित्यं पश्यति इति आदित्यदर्शः हिमवन्तं शृणोति इति हिमवच्छ्रावः ग्रामं गच्छति इति ग्रामगामः इत्यादि स्यात् इत्यतः आह आदित्यं पश्यति इत्यात् इति इत्यादौ अनभिधानान्नेति मूले पश्यन्तु किमुक्तम् आदित्यं पश्यति इत्यादौ अनभिधानान्न नाम एतादृशाः प्रयोगाः न सन्ति कीदृशाः आदित्यदर्शः हिमवच्छ्रावः अतः तत्र अनभिधानान्न किन्न कर्मण्यण् इति न इति भावः एवं खलु कथमिदमुच्यते कथयति एतच्च भाष्ये स्पष्टं नाम कर्मण्यण् इति प्रयोगप्राचुर्यं लक्षीकृत्य एव प्रवर्तते प्रवर्तनीयं वा इति भावः सर्वत्र यत्किमपि कर्मोपपदं स्वीकृत्य धातोः सर्वत्रापि अणप्रत्ययं वयं कर्तुं न शक्नुमः इति भावः अभिधानं तत्र द्रष्टव्यम् अभिधानं च वाङ्मये प्रयोगपरिशीलनेन एव अस्माकं ज्ञातं भवति अग्रे कथयति शीलीति मूले वार्तिकम् अस्ति किं तद् इति चेत् शीलिकामि भक्ष्याचरिभ्यो णः शीलधातुः कामि इति णन्तः धातुः भक्षधातुः आङ्पूर्वकश्च चरधातुः एतेभ्यः णप्रत्ययः वक्तव्यः कर्मणि उपपदे सति वार्तिके द्वे पदे भवतः शीलिकामि भक्ष्याचरिभ्यः इति एकं णः इति च अपरम्
शीलिश्च कामिश्च भक्षिश्च आचरिश्च एतेषाम् इतरेतरयोगद्वन्द्वः अत्र वर्तते। व्याख्याता कथयति शीलि कामि भक्षि आचरि एभ्यः अणप्रत्ययो वाच्येत्यर्थः। कथयति ननु कर्मण्यण इत्यणैव सिद्धे किमर्थम् इदम् इत्यत आह अणोपवादार्थमिति। एवं खलु तत्र मूले उक्तं खलु अणोपवादार्थमिदं वार्तिकम्। एतेभ्यः अण् नापेक्षितः, अतः तस्य बाधनाय इदं वार्तिकम् आरब्धं वर्तते इति भावः। कथयति अण्णन् तत्त्वे तु ङीप् स्यात्, नाम स्त्रीत्वविवक्षायां ङीप् स्यात्, तन्नापेक्षितम्। तदेव कथयति तन्निवृत्त्यर्थम् अणविधानमिति भावः, तदाह मांसशीलेति। एवं खलु कथयति शीलसमाधौ इति भवादिः। इह तु स्वभावतः सेवने वर्तते, नाम सेवनार्थे वर्तते इति भावः। मांसं स्वभावतः सेवमाना इति अर्थः। कस्य मांसशीला इत्येतस्य मांसं शीलयति, नाम मांसं सेवते इति भावः। मांस शीली अणप्रत्ययः भवति। णेरणिटि इत्यनेन णेरलोपः भवति। मांसशील मांसशीला उपपदसमासः अदन्तलक्षणः टाप् भवति। मांसशीला, मांसशीले, मांसशीलाः इत्यादीनि उदाहरणानि च अत्र सिद्ध्यन्ति। अग्रे मांसकामेति, तत्र तदेव मांसं कामयते इति विग्रहे सति तदेव कथयन्नस्ति। मांसं कामयते इति विग्रहः व्याख्याता कथयन्नस्ति। अणप्रत्यये इदम् उदाहरणं सिद्धं भवति। सम्यक्। तदेव अत्र अदन्तलक्षणटापं कृत्वा मांसकामा इति रूपं सिद्धं भवति। वार्तिके अग्रिमः धातुः दृश्यते भक्ष इति। व्याख्याता कथयति मांसं भक्षयते इति विग्रहः। तदेव अदन्तलक्षणटापि सति मांसभक्षा इति उदाहरणं सिद्धं भवति। अन्तिमः धातुः भवति आचरि, आङ्गोपसर्गपूर्वकचरधातुः। व्याख्याता कथयति कल्याणचारेति, कल्याणम् आचरति इति विग्रहः। अपि च कथयति सर्वत्र टाप्, अत्र सर्वत्रापि टाप् भवति इति भावः। कल्याणचारा इत्यत्रापि भवति इति भावः। इति एतद्वार्तिकगतः अयं विशेषः पठितः। अग्रे पुनः वार्तिकान्तरम् अत्र वर्तते। तत्र ईक्षिक्षमिभ्याञ्च इत्यस्ति। कथयति वार्तिकमिदम् ईक्षिश्च क्षमिश्च ईक्षिक्षमी ताभ्याम् ईक्षिक्षमिभ्यां। कथयति अण इति शेषः, नाम अणप्रत्ययो भवति इति भावः। तत्र सुखप्रतीक्षा बहुक्षामा इति अस्ति। तत्र सुखं प्रतीक्षते इति विग्रहे सुखप्रतीक्षा इति भवति। बहुक्षमते, क्षमो सहने इति धातुः भवति खलु। अणप्रत्ययान्ततया अदन्तलक्षणटापि च बहुक्षामा इति रूपं सिद्धं भवति। अग्रे कथयति व्याख्याता कथमिति मूले पश्यामः। कथं तर्हि गङ्गाधरभूधरादयः, एवं खलु, गङ्गां धरति, भुवं धरति, एवं खलु।
एते प्रयोगाः कथं व्याख्याता कथयति कर्मण्यणि गङ्गाधार इत्यादि स्यादिति आक्षेपः कथयति कर्मणः शेषत्वेन मूले उक्तं खलु कर्मणः शेषत्वविवक्षायां भविष्यन्ति नाम प्रकृते व्याख्याता कथयति तथा च कर्मोपपदाभावान् न अण इति भावः एवं खलु प्रकृते कर्मणः शेषत्वविवक्षायां षष्ठी एव भविष्यति सम्बन्धषष्ठी एषा भविष्यति अतः प्रकृते कर्मणि उपपदाभावेन अत्र कर्मण्यण इति न भविष्यति अपि तु पचाद्यजेव भविष्यति पचाद्यच् इत्येव भविष्यति इति भावः अतः गङ्गाधरः भूधरः इत्यादयः प्रयोगाः अत्र सेत्स्यन्ति गङ्गायाः धरति गङ्गायाः भुवः धरति एवमत्र प्रयोगाः ज्ञातव्याः इति भावः नाम कर्मणि षष्ठी अत्र वर्तते कर्मादीनां सम्बन्धमात्रविवक्षायां षष्ठ्येव इति वचनेन इति भावः एवं खलु इति अत्रत्यः कश्चन विशेषः अग्रिमं सूत्रमधुना पठामः अग्रे सूत्रं भवति ह्वावामश्च इति सूत्रे ह्वावामः इति पञ्चमी विभक्तेः एकवचनान्तं पदं भवति च इति अव्ययपदं भवति ह्वाश्च वाश्च माश्च ह्वावामाः ह्वाश्च वाश्च माश्च ह्वावामम् इति वक्तव्यं तस्मात् ह्वावामः एवं पञ्चमी वक्तव्या व्याख्याता किं कथयति पश्यामः ह्वेय स्पर्धायां ह्वेयतन्तुसन्ताने अनयोः कृतात्वनिर्देशः माङ्माने येषां नाम माङ्माने इत्यपि च अस्ति येषां द्वन्द्वात् पञ्चमी एकवचनं नाम द्वन्द्वः भवति ह्वाश्च वाश्च माश्च ह्वावामं तस्मात् ह्वावामः एवं खलु आकारान्तस्यापि वस्तुतः तत्र समाहारद्वन्द्वे एकवचनान्तत्वं खलु सम्पद्यते अपि च ह्रस्वनुपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः च तत्र भवति एवं खलु पञ्चम्यन्ततया अत्र ह्वावामः इति उक्तं वर्तते वस्तुतः अत्र नपुंसकत्वं न भवति समाहारद्वन्द्वे सत्यपि अत्र विश्वपः इतिवत् नाम इति पुल्लिङ्गवत् रूपश्रवणं सौत्रं नाम सौत्रत्वात् अत्र पुंस्तुमुच्यते इति भावः एवं खलु इति विग्रहः अग्रे कथयति व्याख्याता एभ्य इति मूले उक्तं खलु एभ्यः अण स्यात् कथयति कर्मण्युपपदे कर्मण्यण इत्यतः तत्र समग्रस्यापि सूत्रस्य अनुवर्तनं भवति नाम कर्मण्यण इति सर्वमपि अनुवर्तते एभ्यः अण स्यादित्यर्थः इति सूत्रस्य अर्थः उक्तः कर्मणि उपपदे
व्याख्याता कथयति ननु कर्मण्यण इत्येव सिद्धे किमर्थम् इदमित्यतः आह कथयति कापवादः इति केन प्राप्तः भवति कप् प्रत्ययः इति चेत् आतोनुपसर्गे कः इत्यस्य अणपवादस्य वक्ष्यमाणस्य बाधनार्थमित्यर्थः। सः अपवादः अग्रे वक्ष्यते। कथयति माङ् मेङोः इह ग्रहणं नाम हवा वामश्च मा इत्यनेन माङ् अपि च मेङ् इति द्वौ अत्र गृह्येते। न तु मामाने इत्यस्य कुतः अकर्मकत्वात् मामाने इति तु अकर्मकत्वात् अत्र न गृह्यते इति भावः। समीचीनम्। उदाह्रियते स्वर्गह्वायः इति। स्वर्गं ह्वयते इति विग्रहः। स्वर्ग ह्वे अण् तत्र आदेश उपदेशेषु इत्यनेन आत्वं भवति। स्वर्ग ह्वा अ आतो युक्चणकृतोः इत्यनेन युगागमः भवति। स्वर्गह्वाय अ स्वर्गह्वाय विभक्तिकार्ये कृते स्वर्गह्वायः इति रूपं तत्र सिद्धं भवति। ततः तन्तुवायः इति अस्ति अग्रे उदाहरणं। वेधातुः स्वीक्रियते। तन्तुं वयति इति विग्रहः। तन्तु वे अण् आदेश उपदेशेषिति आत्वं तन्तु वा अ युगागमः तन्तुवाय तन्तुवाय विभक्तिकार्ये कृते तन्तुवायः इति प्रयोगः सिद्धः भवति। ततः धान्यमायः तत्र धान्यं मायते। धान्य उपपदत्वात् मा धातोः ह्वावामश्च इत्यनेन अणप्रत्ययः युगागमः धान्यमाय अधान्यमाय मे इति स्वीक्रियते चेत् आत्वं तस्य विधेयं तदनन्तरं युगादिकं कृत्वा धान्यमायः इति रूपं सिद्ध्यति इति एतावान् विशेषः एतत् सूत्रगतः भवति। समीचीनं। व्याख्याता कथयति यद्यपि पराभिभव इच्छायां स्पर्धायां पराभिभवस्य कर्मणः धात्वर्थेन उपसंग्रहात् अकर्मकः इत्युक्तम्, तथापि इह अभिभवेच्छा धात्वर्थः। स्वर्गम् अभिभवितुं वाञ्छति इत्यर्थः। कस्य स्वर्गह्वाय इति धातोः विषये इदमुच्यमानं वर्तते। अन्तरङ्गत्वात् आत्वे कृते आतो युक् अर्थेः पूर्वम् आत्वं भवति आदन्तत्वं सम्प्राप्य युगागमः भवति। एवम् अग्रेपि नाम अन्येषु उदाहरणेषु अपि इदम् अवगन्तव्यम् इति उच्यते। इति एतत् सूत्रगतः कश्चन विशेषः अत्र भवति। इदानीम् अग्रिमं सूत्रं वयं पश्यामः, पठामः। अग्रे सूत्रं भवति आतोनुपसर्गे कः इति। सूत्रे आतः इति प्रथमं पदं पञ्चम्यन्तं भवति। ततः अनुपसर्गे
इति सप्तम्यन्तं पदान्तरं भवति। कः इति प्रथमान्तं। न उपसर्गः अनुपसर्गः तस्मिन् अनुपसर्गे एवमत्र विग्रहः उच्यते। समीचीनं। सूत्रस्य अर्थः द्रष्टव्यः। प्रकृतिकर्मण्यण इत्यतः कर्मणि इत्यनेन वर्तते। धातोः प्रत्ययः परश्च एतेषां च अनुवृत्तिः लभ्यते। तत्र सूत्रस्य अर्थः भवति आदन्तात् धातोः अनुपसर्गात् कर्मणि उपपदे कः स्यात् न अण्, अण् तु न भवति इति। सम्यक्। अग्रे अत्र उदाहरणं साधनीयम् अस्ति अस्माभिः। अग्रे कथयति मूले आतो लोपः गोदः नाम इदमत्र उदाहरणं भवति। व्याख्यात्रा तु यद्यपि एतदुदाहरणविषये न किमपि उक्तं वर्तते, परन्तु अस्माभिः इदं साधनीयं वर्तते। तत्र गां ददाति इति विग्रहे गाम् इति उपपदे क्षन्तव्या दा धातोः आतोनुपसर्गे कः नाम अत्र उपपदम् अनुपसर्गं वर्तते, नाम उपसर्गभिन्नं वर्तते। अतः दा धातोः कप्रत्ययः भवति। प्रकृते आतोलोपि इति च इत्यनेन आकारस्य लोपः भवति। गोद् आ गोदा विभक्तिकार्ये कृते गोदः इति रूपं सिद्धं भवति। ततः अग्रे उदाहरणं दृश्यते। पार्षणित्रं व्याख्याता कथयति पार्षणिः पादमूलभागः एवं खलु। पादस्य मूलभागः पार्षणिः इत्युच्यते। तन्त्रायते त्रयं पालने इति धातुः भवति। तं पार्षणिं त्रायते इति पार्षणित्रः पार्षणित्रम् एव नपुंसकलिङ्गे साधितं वर्तते। तर्हि पार्षणी इति उपपदे सति पार्षणिम् इति उपपदे सति त्रयं पालने अर्थात् त्रयी इति धातोः कप्रत्यये आदे च उपदेशेषति इत्यनेन सूत्रेण आत्वं क्रियते। पार्षणि त्रा अम् आतोलोप इति च इत्यनेन क्षन्तव्य पार्षणि त्रा आ क इत्येतस्य अ अवशिष्यते खलु। आतोलोप इत्यनेन आतोलोप इति च इत्यनेन आलोपे सति पार्षणि तृ अपार्षणित्र विभक्तिकार्ये कृते पार्षणित्रम् इति सिद्धं भवति। ततः तद् व्याख्याता कथयन्नस्ति त्रयं पालने आत्वे कृते कः अस्तु। दलकृत्यम् अनुपसर्गे किम् एवं खलु। गोसन्दायः इति कथयति अणि आतः युक् इति एवं खलु। तत्र गोसन्दाय इत्यत्र गां सन्ददाति इति विग्रहे प्रकृते उपसर्गः अस्ति दा धातोः पूर्वं सम् इति कारणात् उपसर्गोऽपि अत्र उपपदभूतः अथवा गोधातोः पूर्वं सम् इत्यपि एकं पदं प्रयुक्तं वर्तते, तच्च उपसर्गभूतं भवति इति कृत्वा प्रकृते अण् न भवति, क्षन्तव्य क न भवति, अपि तु अणेव भवति।
अणि सति युकः अवसरः भवति, णित् परकत्वं लभ्यते। अतः आतो युक् चिण् कृतोः इत्यनेन युकि सति गोसन्दायः मकारस्य सम् इति मकारस्य अनुस्वारः परसवर्णत्वेन च नकारः तत्र लभ्यते, गोसन्दायः इति साध्यते। सम्यक्। अग्रे प्रकृते वार्तिकमेकं पठ्यते। व्याख्याता कविदौ सर्वत्रेति इति कथयति। तत्र मूलं पश्यामश्चेत् कविदौ सर्वत्र सम्प्रसारणिभ्यो डः इत्युच्यते। कविदौ इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। सर्वत्र इति अव्ययं भवति। सम्प्रसारणिभ्यः इति पञ्चम्यन्तं भवति, डः इति प्रथमान्तं भवति। तत्र कस्य विधिः कविधिः तस्मिन् कविधौ सम्प्रसारणम् अस्य अस्ति इति सम्प्रसारणी, सम्प्रसारणिन् इति नकारान्तः शब्दः अत्र सिद्धः भवति। सम्यक्। तस्य बहुवचने सम्प्रसारणिभ्यः इति प्रयोगः भवति। एवं खलु। व्याख्याता कथयति वार्तिकमिदम्। अग्रे कथयति सर्वत्र कविधौ सम्प्रसारणार्हेभ्यः कापवादः डप्रत्ययः वाच्यः। सम्प्रसारणेभ्यः केभ्यः धातुभ्यः इति भावः। सम्प्रसारणिनः अत्र के सन्ति चेत् धातवः सन्ति इत्यर्थः। सम्यक्। उदाह्रियते ब्रह्मजिनाति ब्रह्मज्यः। व्याख्याता कथयति ज्यावयोहानौ अस्माड्डः नाम ब्रह्मन् इति उपपदे सति ज्यावयोहानौ इति धातोः डप्रत्ययः तस्य अ अवशिष्यते। ग्रहिज्यावैवधिवष्टि इत्यनेन सूत्रेण तत्र प्रकृते सम्प्रसारणं भवितुम् अर्हति स्म। एवं खलु। तदेव व्याख्याता क्रियते डित्तु सामर्थ्यात् अभस्यापिटेर्लोपः नाम ज्या इत्यत्र यः आकारः वर्तते तस्य लोपः भवति। अग्रे कथयति अत्र कप्रत्यये सति कित्वात् ग्रहिज्या इति सम्प्रसारणं प्रसक्तं। नाम यदि कप्रत्ययः एव क्रियते स्म तर्हि ग्रहिज्या वैविधि इत्यनेन प्रकृते सम्प्रसारणं भवितुम् अर्हति स्म। अर्थात् इदं सम्प्रसारणं प्राप्नोति स्म ज्या इति धातुः ग्रहिज्या इत्यनेन सूत्रेण। अतः तादृशे प्रसङ्गे नाम कप्रत्यये सति यस्य सम्प्रसारणं भवितुम् अर्हति तस्य क न ड एव भवतु इत्युच्यते। अत एव कथयति अतो ड एव न तु कः। डप्रत्यये सति सम्प्रसारणं न भवति। सम्प्रसारणाभावे डित्तु सामर्थ्यादभस्यापिटेर्लोपः इति न्यायं पुरस्कृत्य तत्र टेः इत्यनेन सूत्रेण आ इत्यस्य लोपे सति ब्रह्मज्य अब्रह्मज्य सुप्रत्ययः नाम विभक्तिकारे कृते सति ब्रह्मज्यः इति प्रयोगः अत्र सिद्धः भवति। समीचीनम्। ततः अग्रे कथयति सर्वत्र ग्रहणात् आतश्चोपसर्गे। सर्वत्र इत्युक्तं खलु। व्याख्याता कथयति उपसर्गे उपपदे आतोपि ड एव न तु आतश्चोपसर्गे इति कः। सर्वत्र ग्रहणादित्यन्वयः। अन्यथा अन्यतरस्य विधिवा भवति प्रतिषेधो वा इति न्यायः पूर्वं पठितः खलु। इति न्यायात्
आतोपसर्गे कः इत्येव बाध्यता न तु आतश्चोपसर्गे इति कप्रत्ययः इति भावः। अतः सर्वत्र ग्रहणात् आकारान्तः यदि कोऽपि वर्तते तर्हि तस्मादपि तत्र डप्रत्यये एव भवति इति भावः। किं साधनीयम्? आहवः प्रह्वः अत्र आङ् उपसर्गपूर्वकात् ह्वे धातुः, प्र उपसर्गपूर्वकात् हे धातुः च भवति। तदेव व्याख्याता कथयति अत्र आतश्चोपसर्ग इति कं बाधित्वा ड एव डप्रत्यय एव भवति इति। कः न भवति सर्वत्र ग्रहणसामर्थ्यात्। यथा सम्प्रसारणीय अस्ति अयं धातुः कप्रत्यये परतः। सम्यक्। अतः डप्रत्यये आत्वे अपि च डित्तुसामर्थ्यादभस्यापिटेर्लोपे आहु आहव प्रह्व प्रह्व विभक्तिकार्ये कृते सति आहवः प्रह्वः इत्यादीनि रूपाणि अत्र सिद्धानि भवन्ति। आह्वयति इति आहवः, प्रह्वयति इति प्रह्वः। एवं खलु इति अयं विशेषः प्रकृते वर्तते। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। सूत्रं मूले व्याख्यायां च दृश्यते सुपिस्थः इति। तत्र सुपि इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। स्थः स्थः इति प्रथमान्तं, प्रथमाविभक्तेः नैव, स्थः इति तु पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति आम् ततः पूर्वमत्र किं किम् अनुवर्तते द्रष्टव्यम्। आदोनुपसर्गे कः इत्यतः कः इत्यनुवर्तते। धातोः प्रत्ययः परश्च एते च अत्र लभ्यन्ते। व्याख्याता कथयति योगो विभज्यत इति। मूले पश्यन्तु सुपीति योगो विभज्यते नाम सुपि इति एकं सूत्रं क्रियते, स्थः इति च पञ्चम्यन्तं पदं यद् वर्तते तत् पृथक्तया सूत्रत्वेन स्वीक्रियते। तस्य प्रयोजनमस्ति, अचिरेण तत् प्रयोजनं स्फुटी भविष्यति। कथयति इदं भाष्ये स्पष्टं नाम योगविभागः भाष्योक्तः स्वकल्पनया न क्रियते। कथयति तत्र सुपीत्यंशं व्याचष्टे नाम सुपि इति प्रथमं सूत्रम् अत्र विभक्तं सूत्रं यद् वर्तते तस्य अर्थं कथयति। किं सुप्युपपदे सुप्युपपद इति व्याख्याता कथयति। मूले पश्यामः सुप्युपपदे आदन्तात् कः स्यात् खलु नाम सुबन्ते उपपदे सति आदन्तात् धातोः क प्रत्ययः भवति इति भावः। व्याख्याता कथयति इदं केवलोपसर्गे व्यर्थम् आतश्चोपसर्गे इत्येव सिद्धेः। कर्मण्युपपदे अपि एतद् व्यर्थमेव। आतोनुपसर्गे कः इत्यारम्भात् मत्वा उदाहरति द्वाभ्यामिति नाम क्वचित्तु अस्य प्रयोजनम् अस्ति एव। किं कथयति द्वाभ्यां पिबति इति द्विपः एवं खलु। द्वाभ्यां पिबति इत्यत्र द्वि उपपदे सति पादहतोः पा इति आकारान्तः पादहतोः प्रकृते कप्रत्ययः भवति। द्वि इति प्रकृते उपसर्गभिन्नं भिन्नत्वं भजते। द्विपा क आतुलोपे इति च द्विप द्विपा विभक्तिकार्ये कृते सति द्विपः इति रूपं सिद्धं भवति। एवं खलु इति इदं साधितम्। अग्रे समस्थः विषमस्थः इति। तत्र समे तिष्ठति इति समस्थः सम उपपदत्वे सति स्था धातोः कप्रत्यये सति समस्थः आतुलोपे इति च अत्रापि ज्ञेयम्।
विषमस्थः विषमे तिष्ठति प्रकृते विषम उपपदे सति स्था धातोः कप् प्रत्यये सति विषमस्थः इति रूपं सिद्धं भवति अकारान्तपुल्लिङ्गवतरूपाणि सम्यक् ततः इति मूले उक्तं खलु ततः स्थः नाम द्वितीयं सूत्रं योगविभागानन्तरं सुपिति प्रथमं यत् सूत्रं लब्धं तद् व्याख्यातं द्वितीयं सूत्रं यत् स्थः तद्विषये कथयति तस्य अर्थः अपि कथयति किं सुपि तिष्ठतेः कः स्यात् नाम सुपि उपपदे स्था धातोः कप् प्रत्ययः भवति इति भावः एवं खलु अतः योगविभागद्वारा सुपि इत्यनेन स्था धातु भिन्नधातवः ये आसन् पा एवं खलु तेभ्यः कप् प्रत्यये सति अस्माभिः द्विपः इत्यादीनि रूपाणि साधितानि सुपि इत्यत्र तिष्ठतेः कः स्यात् इत्युक्तम् सुपि तिष्ठते नाम सुप्युपपदे तिष्ठतेः कः प्रत्ययः भवति सम्यक् व्याख्याता कथयति सुपि इत्यंशस्य व्याख्यानानन्तरं स्थ इत्यंशो व्याख्यायत इत्यर्थः एवं खलु अग्रे कथयति ननु सुपि इत्यंशेनैव सिद्धे किमर्थम् इदमित्यत आह एवं खलु सुपि एतावता एव इदमपि खलु सेत्स्यति स्म स्थः इति कुतः पृथक्तया सूत्रं कर्तव्यम् अतः आकारान्तेषु तत्र स्था इत्यपि अन्तर्भवत्येव खलु अतः तत्र उच्यते किमर्थमिदमित्यतः आरम्भसामर्थ्यादिति मूले द्रष्टव्यम् आरम्भसामर्थ्यात् भावे कथयति कर्तरि सुपि इति पूर्वसूत्रेण सिद्धः इति कर्तरिकृत् इति नानुवर्तते एवं खलु आरम्भसामर्थ्यात् तदनन्तरम् एषा एव पङ्क्तिः खलु व्याख्यायम् एवम् एवं किं कथयति कर्तरि सुपि इति पूर्वेण नाम पूर्वसूत्रेण एव सिद्धः कः क सिद्धः इह कर्तरिकृत् इति नानुवर्तते कर्तरिकृत् इत्येतस्य अत्र अनुवर्तनं न भवति कथयति अनिर्दिष्टार्थत्वात् गुप्तिचिकितभ्यः सन् इत्यादिवत् स्वार्थिकोऽयं नाम अयं कप् प्रत्ययः स्वार्थिकः भवति स्वार्थश्च भावः एव इति भाष्ये स्पष्टं स्वार्थः भावः एव भवति नित्योपपदसमासार्थत्वात् नाम नित्य उपपदसमास नाम नित्यतया उपपदसमासः समासार्थत्वात् प्रकृते तत्र स्वार्थ एव कप् प्रत्ययः भवतु एतदर्थं स्थ इति योगविभागः पृथक्तया कृतः वर्तते स्था धातोः भाष्ये इदम् उक्तं वर्तते कथयति अत एव ल्युडन्तेन अश्वपदविग्रहं दर्शयन्नाः आखूनाम् उत्थानम् आखुत्थ इति आखूनाम् उत्थानम् आखूत्थः इति अस्ति नाम अत्र भावे एव अयं कप् प्रत्ययः वर्तते तर्हि प्रकृते आखुत्थः नाम कोऽर्थः आखूनाम् उत्थानम् इति भावः आखुः नाम मूषकः मूषिको वा तेषाम् उत्थानार्थः एव अत्र गम्यते आखु उपपदे सति उदुपसर्गाच्च स्था धातोः कप् प्रत्ययः अयं भावार्थः एव भावे एव विधीयते कर्तृकृत् इत्येतस्य बाधनाय प्रकृते अयं विषयः उच्यमानः वर्तते समस्थः विषमस्थः इति सम विषम इति एतद् उपपदद्वयपूर्वकत्वात् स्था धातोः कप् प्रत्ययः
सुपिस्थः इत्यनेनैव सिद्धः। सम्यक्। परन्तु योगविभागस्य प्रयोजनं तु सरलतया कथयामि चेत् कस्मिंश्चित् उपपदे सति स्थाधातोः भावे एव तत्र प्रत्ययः भवतु इत्येतदर्थम्। अतएव आखूनाम् उत्थानम् आखुत्थः इत्युच्यते। भावल्युडन्तत्वम् अत्र अस्वपदविग्रहेण उच्यमानं वर्तते। आखुत्थः इति तत्र सिद्धं पदं भवति। अन्येषामपि उत्थानम् एवं भवितुम् अर्हति। राज्ञाम् उत्थानं राजोत्थः, तत्र भावः उपपदसमासः एव, कप्रत्यय एव। योगविभागसामर्थ्येन भावे अपि एवम् उदाहरणानि साध्यन्ते इति भावः। एवं खलु। इत्येतदर्थम् अयं योगविभागः वर्तते इति अत्र अयं विशेषो भवति। सम्यक्। इदानीम् अग्रे आष्टमिकानि कानिचन सूत्राणि उच्यमानानि वर्तन्ते। सूत्रद्वयम् आष्टमिकम्, अष्टमाध्यायस्थम्। तत्र विशिष्य षत्वविषयकम् इदं सूत्रद्वयं भवति। व्याख्यायाम् अपि च मूले इदं सूत्रम् उक्तं वर्तते, पृष्ठोऽग्रगामिनि इति। तत्र पृष्ठः इति प्रथमं पदं प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। अग्रगामिनि इति सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं भवति। अग्रे गच्छति अथवा अग्रे गन्तुं शीलं यस्य सः अग्रगामी, तस्मिन् अग्रगामिनि। समीचीनम्। आम्। तत्र सूत्रार्थः अथवा सूत्रविषये व्याख्यात्रा उच्यमानं वर्तते। किं कथयति? प्रपूर्वात् स्थाधातोः आतश्चोपसर्ग इति कप्रत्यये आतो लोपे प्रस्थशब्दः। एवं खलु। सः अग्रगामिनि वाच्ये कृतशत्वः निपात्यते। इणकवर्गाभ्यां परत्वाभावात् षत्वस्य न प्राप्तिः, नाम षत्वम् अत्र न प्राप्यमाणम् आसीत् कथञ्चिदपि, अतः षत्वस्य प्रकृते निपातनमेव कृतमिति भावः। स्थधातोः सकारस्य षकारत्वेन निपातनं, पृष्ठ ततष्टुत्वं पृष्ठ इति जायते। अग्रे कथयति प्रतिष्ठते इति। मूले पश्यामः किं कथयति? प्रतिष्ठते इति प्रतिष्ठो गौः। एवं खलु। कोऽर्थः? अग्रे गच्छति इत्यर्थः। उपसर्गवशात् न अयम् अर्थः लभ्यते इति भावः। अग्रे पृष्ठो गौः इति अग्रगामीरित्यर्थः, नाम अयं गौः अग्रगामी वर्तते इति भावः। एवं पृष्ठोश्वो इत्यादि, नाम पृष्ठोश्वः इत्यादयः अन्येपि प्रयोगाः अत्र अस्माभिः साधयितुं शक्यन्ते। पृष्ठः सैनिकः इत्यपि भवितुम् अर्हति। पृष्ठः वीरः, पृष्ठः शुनकः इति कथञ्चित् अत्र अस्माभिः प्रयोगाः सन्दर्भानुसारम् एतेषां प्रयोगाः, अस्य शब्दस्य प्रयोगः कर्तुं शक्यते इति भावः। समीचीनम्। इति एतावानेव विशेषः अस्मिन् सूत्रे भवति।
इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्रे व्याख्याता कथयति अम्बाम्ब। मूले सूत्रं पश्यामश्चेत् एतदपि अष्टमाध्यायस्य तृतीयपादस्य 97तमं सूत्रं भवति। तत्र अम्बाम्बगो भूमि सव्यापद्वित्रिकुशे कुशङ्क्वङ्गुमञ्जिपुञ्जि परमे बर्हिर्दिव्यग्निभ्यस्थः इति सूत्रं भवति। सूत्रे द्वे पदे स्तः। अम्बाम्बगो भूमि सव्यापद्वित्रिकुशे कुशङ्क्वङ्गुमञ्जिपुञ्जि परमे बर्हिर्दिव्यग्निभ्यः इति पञ्चम्यन्तम् एकं पदम्। खलु स्थः इति च तत्र प्रथमान्तम् अपरं पदं भवति। व्याख्याता कथयति अम्ब आम्ब गो भूमि सव्ये आपा द्वि त्रि कुशे कु शङ्कु अङ्गु मञ्जि पुञ्जि परमे बर्हिस् दिवि अग्नि येषामष्टादशानां द्वन्द्वः। 18 शब्दाः अत्र एते सन्ति अम्बादयः, येषां द्वन्द्वः भवति। खलु तत्र नाम द्वन्द्वः अपि कः? इतरेतरयोगद्वन्द्वः भवति इति भावः। प्रकृते इण्कोः अपदान्तस्य मूर्धन्यः अनयोः अधिकारः भवति। सडे साडः सः सहे साडः सः इत्यतः सः इति च अनुवर्तते। अर्थः कः? अम्बाम्बादयः सन्ति खलु 18। एभ्यः परतः कप्रत्ययान्तः स्थशब्दः यदि भवति तर्हि तस्य सकारस्य मूर्धन्यादेशः षकारः, नाम मूर्धन्यः षवर्णः भवति इति भावः। सम्यक्। तत्र मूले कथयति स्थ इति कप्रत्ययान्तस्य अनुकरणं, नाम कप्रत्ययान्तः यः स्थ इति शब्दः सिद्ध्यति तस्य अनुकरणं सूत्रे कृतं वर्तते प्रथमान्ततया इति भावः। सम्यक्। षष्ठ्यर्थे प्रथमा इति कथयति। एषा षष्ठ्यर्थे प्रथमा अस्ति इति। अस्य स्थ इति शब्दस्य यः सकारः तस्य स्थाने षत्वम् इति भावः। एवं खलु। तत्र यत्र विशेषः अस्ति तदेव कथयन् अस्ति मूले तु दुष्ठति, परन्तु ततः पूर्वं सूत्रार्थः अपि उक्तः एभ्यः स्थस्य सस्य षः स्यात् अस्तु। परन्तु यत्र विशेषः अस्ति तमेव दुष्टः इत्यादि उदाहरणं, तदेव दुष्ट इत्यादि उदाहरणं कथयन् अस्ति ग्रन्थकारः। व्याख्याता तु अत्र यानि उपपदानि परिगणितानि सन्ति तानि एकैकमपि स्वीकृत्य उदाहरणानि आरम्भादेव कथयन् अस्ति। यथा अम्ब इति अस्ति प्रथमः शब्दः, तत्र व्याख्यात्रा उच्यते उदाहरणम् अम्बष्ठः इति। अत्र अम्ब उपपदत्वात् स्था धातोः कप्रत्ययः सति स्थ इति सिद्ध्यति। अम्बस्थ प्रकृतसूत्रेण षत्वं विधीयते। अम्बष्ठ ष्टुनाष्टु इत्यनेन ष्टुत्वे सति अम्बष्ठः इति रूपं सिद्धं भवति। अत्र अम्ब द्वितीयशब्दः आम्ब इति भवति। अतः तमादाय नाम आम्ब इत्यादीन् अन्यान् अवशिष्टान् शब्दान् आदाय उदाहरणानि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य षष्ठः एष पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।